ఓం శ్రీ సాయిరామ్. వేద పురుషుడైన భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య పాదార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణా తరగతికి సాదరంగా ఆహ్వానం పలుకుతున్నాం. ఈనాడు మనం నేర్చుకోబోయే మంత్రం దుర్గా సూక్తం. ఇక ఆలస్యం చేయకుండా కార్యక్రమాన్ని గణపతి ప్రార్థనా మంత్రంతో ప్రారంభించుకుందాం. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ఓం. ఒక్కొక్క లైను ఒకసారి చెప్పిన తర్వాత రెండుసార్లు మీరు తిరిగి దాన్ని చెప్పండి. ఓం జాతవేదసే సునవామా. ఓం జాతవేదసే సునవామా. ఓం జాతవేదసే సునవామా. సోమమరాతి యతో. సోమమరాతి యతో. సోమమరాతి యతో. నిదహాతి వేదః. నిదహాతి వేదః. నిదహాతి వేదః. సోమమరాతి యతో నిదహాతి వేదః. సోమమరాతి యతో నిదహాతి వేదః. సోమమరాతి యతో నిదహాతి వేదః. ఓం జాతవేదసే సునవామ సోమమరాతి యతో నిదహాతి వేదః. ఓం జాతవేదసే సునవామ సోమమరాతి యతో నిదహాతి వేదః. ఓం జాతవేదసే సునవామ సోమమరాతి యతో నిదహాతి వేదః. సనః పర్షదతి. సనః పర్షదతి. సనః పర్షదతి. దుర్గాణి విశ్వా. దుర్గాణి విశ్వా. దుర్గాణి విశ్వా. సనః పర్షదతి దుర్గాణి విశ్వా. సనః పర్షదతి దుర్గాణి విశ్వా. సనః పర్షదతి దుర్గాణి విశ్వా. నావేవ సింధుం దురితాత్యగ్నిః. నావేవ సింధుం దురితాత్యగ్నిః. నావేవ సింధుం దురితాత్యగ్నిః. సనః పర్షదతి దుర్గాణి విశ్వా నావేవ సింధుం దురితాత్యగ్నిః. సనః పర్షదతి దుర్గాణి విశ్వా నావేవ సింధుం దురితాత్యగ్నిః. సనః పర్షదతి దుర్గాణి విశ్వా నావేవ సింధుం దురితాత్యగ్నిః. తామగ్నివర్ణాం. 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 తపసా జ్వలంతీం. తపసా జ్వలంతీం. తపసా జ్వలంతీం. తామగ్నివర్ణాం తపసా జ్వలంతీం. తామగ్నివర్ణాం తపసా జ్వలంతీం. తామగ్నివర్ణాం తపసా జ్వలంతీం. వైరోచనీం. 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 కర్మఫలేషు జుష్టాం. కర్మఫలేషు జుష్టాం. कर्मफलेषु जुष्टां वैरोचनीं कर्मफलेषु जुष्टां वैरोचनीं कर्मफलेषु जुष्टां वैरोचनीं कर्मफलेषु जुष्टां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं दुर्गां देवीगुं दुर्गां देवीगुं शरणमहं प्रपद्ये शरणमहं प्रपद्ये शरणमहं प्रपद्ये दुर्गां देवीगुं शरणमहं प्रपद्ये दुर्गां देवीगुं शरणमहं प्रपद्ये दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः सुतरसि तरसे नमः सुतरसि तरसे नमः दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अग्ने त्वं पारयानव्यो अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति अस्मान् स्वस्तिभिरति अस्मान् स्वस्तिभिरति. ఇక్కడ మనం ఒకటి జాగ్రత్తగా గుర్తుపెట్టుకోవాల్సింది, అస్మాన్ స్వస్తిభిరతి దాంట్లో అస్మాన్ తర్వాత ఒత్తు థ తర్వాత స్వస్తిభిరతి, సో అది కలిపి అస్మాన్ స్వస్తిభిరతి. సో మనం చాంట్ చేసేటప్పుడు కొంచెం జాగ్రత్తగా ఆ ఒత్తు థాని పలకి జాగ్రత్తగా చాంట్ చేయాలి. ఒకసారి కలిపి మరి చాంట్ చేసుకుందాం. అస్మాన్ స్వస్తిభిరతి अस्मान् स्वस्तिभिरति अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा दुर्गाणि विश्वा दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथिवी पूश्च पृथिवी पूश्च पृथिवी बहुला न उर्वी बहुला न उर्वी बहुला न उर्वी पूश्च पृथिवी बहुला न उर्वी पूश्च पृथिवी बहुला न उर्वी पूश्च पृथिवी बहुला न उर्वी भवातोकाय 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 तनयाय संयोः तनयाय संयोः तनयाय संयोः पूश्च पृथिवी बहुला न उर्वी भवातोकाय तनयाय संयोः पूश्च पृथिवी बहुला न उर्वी भवातोकाय तनयाय संयोः पूश्च पृथिवी बहुला न उर्वी भवातोकाय तनयाय संयोः विश्वानिनो दुर्गः विश्वानिनो दुर्गः। विश्वानि नो दुर्गः जातवेदः सिन्धुम् जातवेदः सिन्धुम् जातवेदः सिन्धुम् न नावा दुरिताति पर्षि न नावा दुरिताति पर्षि न नावा दुरिताति पर्षि सिन्धुन्न नावा दुरिताति पर्षि सिन्धुन्न नावा दुरिताति पर्षि सिन्धुन्न नावा दुरिताति पर्षि विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिताति पर्षि विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिताति पर्षि विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिताति पर्षि अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा गृणानोऽस्माकं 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 बोध्यविता तनूनां बोध्यविता तनूनां बोध्यविता तनूनां अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् पृतनाजितगुम् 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 सहमानमुग्रमग्निगुम् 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 हुवेम परमात् सधस्थात् हुवेम परमात् सधस्थात् हुवेम परमात् सधस्थात् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् स नः पर्षदति स नः पर्षदति स नः पर्षदति दुर्गाणि विश्वा दुर्गाणि विश्वा दुर्गाणि विश्वा क्षामद्देवो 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 अतिदुरितात्यग्निः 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 स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो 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 अध्वरेषु सनाच्च होता अध्वरेषु सनाच्च होता अध्वरेषु सनाच्च होता नव्यश्च सत्सि नव्यश्च सत्सि नव्यश्च सत्सि प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि। प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं स्वाञ्चाग्ने तनुवं स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च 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 सौभगमायजस्व सौभगमायजस्व सौभगमायजस्व। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व। गोभिर्जुष्टमयुजो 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 निषिक्तं तवेन्द्र विष्णो निषिक्तं तवेन्द्र विष्णो निषिक्तं तवेन्द्र विष्णो। रनुसञ्चरेमा रनुसञ्चरेमा रनुसञ्चरेमा। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रनुसञ्चरेमा। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रनुसञ्चरेमा। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रनुसञ्चरेमा। नाकस्य पृष्ठमभिसंवसानो नाकस्य पृष्ठमभिसंवसानो नाकस्य पृष्ठमभिसंवसानो। वैष्णवीन् लोक इह मादयन्ताम् वैष्णवीन् लोक इह मादयन्ताम् वैष्णवीन् लोक इह मादयन्ताम्। नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम्। नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम्। नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे ॐ कात्यायनाय विद्महे ॐ कात्यायनाय विद्महे। कन्याकुमारि धीमहि कन्याकुमारि धीमहि कन्याकुमारि धीमहि। तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ శాంతి శాంతి శాంతిః. మనం ఈ దుర్గా సూక్తం మంత్రం ప్రారంభం నుంచి ఇక్కడ వరకు ఒకసారి కలిపి చెప్పుకుందాం. శృతిని కొద్దిగా మనం పెంచుకుందాం. ఓం జాతవేదసే సునవామసో మమరాతి యతో నిదహాతి వేదః स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय संयोः। विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननाव दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्तात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषितमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णुरनुसञ्चरेम। नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति శాంతిః. ఈనాటి వేదం శిక్షణ తరగతిలో మనం దుర్గా సూక్తం నేర్చుకోవడం జరిగింది. ఈనాటి కార్యక్రమాన్ని ఇంతటితో ముగించే ముందు క్షమాప్రార్థనా మంత్రాన్ని చెప్పుకుందాం. వచ్చే వారం మరొక చక్కని వేద మంత్రంతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. అపరాధసహస్రాణి క్రియంతే హర్నిశం మయా దాసోయమితి మాం మత్వా క్షమస్వ సాయీశ్వర. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష సాయీశ్వర. హరి ఓం తత్సత్ శ్రీ సాయీశ్వరార్పణమస్తు. ఓం శాంతి శాంతి శాంతి.